श्री राम जय राम श्री राम जय जय राम। नारायण समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपरां। श्री गुरु शरण सरोज रज निजमन मुकुर सुधार वर्णो रघुबर विमल जस जोदायक फलचार। ओम श्री सीतारामचंद्राभ्यां नमः उमा महेश्वराभ्यां नमः श्रीकारमुखी दक्षिणेश्वरांतरकाशीनुते नमः। ओम श्री श्रीमद्भगवद्गीता अथ त्रयोदशो अध्यायः। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रयोर्ज्ञानं यत्तद्ज्ञानं मतं मम। तत्क्षेत्रं यच्च यद्यादिक्ष्या यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। मा भूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः। इच्छा द्वेषा सुखं दुःखं संघातश्चेतनाधृतिः एतच्छेत्रं समासेन सविकारमुदाहृतम्। अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यं मनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम्। असक्तिरनभिस्वङ्गं पुत्रदारा गृहेर्गृहादिषु नित्यं च समचित्तत्वमिष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वमरतिर्जनसंसदि। अध्यात्मज्ञानमानित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ज्ञात्वा अमृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नाम सदुच्यते। सर्वतः पाणिपादं तत्सर्वतोऽच्छिशिरोमुखं सर्वतः श्रुतिमान् लोके सर्वमावित्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभिश्चैव निर्गुणं गुणभोक्तृतं। बहिरन्तस्य भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्तिके च तत्। अविभक्तं च भूतेषु विभक्तिमेव च स्थितं भूतभर्तिं च तज्ज्ञेयं यशिष्णुं प्रविष्णु च। ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते। ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्व विष्ठितम्। इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः। मद्भक्त एतद्विज्ञाय मद्भायोपपद्यते। प्रकृतिं पुरुषं चैव विद्वद्यनादि उभावपि विकारांश गुणाश्चैव विद्धि प्रकृतिसम्भवान्। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सत्सद्यो निजन्मसु। उपद्रष्टानुमन्ता च भर्ता भोक्त्वा महेश्वरः परमात्मेति चाप्युक्तो देहे अस्मिन् पुरुषः परः। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न सद्भूयो विजायते। ध्यानेनात्मनि पश्यन्ति केचिदात्मनमात्मनः अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे। अन्ये त्वमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चाति तरन्नेव मृत्युं श्रुतिपरायणाः। यावत् संजायते किंचित् सत्त्वं स्थावरजङ्गमं क्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं
विनश्यस्य विनश्यन्ते यः पश्यति स पश्यति समं पश्यनि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परागतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं च पश्यति यदा भूतो पृथग्भावमेकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्व निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थो कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्ते कः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेव मंत्रं ज्ञानचक्षुषा भूतो प्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योगो नाम त्रयोदशो अध्यायः। श्रीराम